स्मरामि देव देवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये एकाक्षरं एकदन्तं एकं ब्रह्मसनातनं एकमेवाद्वितीयं च नमामि ऋणमुक्तये महागणपतिं देवं महासत्वं महाबलं महाविघ्नहरं शंभोः नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णसर्पोपवीतं च नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये पीतांबरं पीतवर्णं पीतगंधानुलेपनं पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये धूम्रांबरं धूम्रवर्णं धूम्रगंधानुलेपनं होमधूमप्रियं देवं नमामि ऋणमुक्तये पालनेत्रं पालचंद्रं पाशांकुशधरं विभुं चामरालंकृतं देवं नमामि ऋणमुक्तये इदं तृणहरं स्तोत्रं संध्यायां यः पठे नरः षड्मासाभ्यांतरेणैव ऋणमुक्तो भविष्यति इति ऋणविमोचन महागणपतिस्तोत्रम्।